श्री महाविष्णु स्तोत्रम्। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णु रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविंद महायज्ञ स्वरूपक महाविष्णु ध्रुवेशाद्य जगद उत्पत्ति कारण मत्स्यावतारे वेदानां उद्धाराधार रूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृतात्ते करेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थ मादिसूकररूपधृक् मह्योदार कृतोद्योग कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरधृतांगं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तं महीं योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ यौषौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टांगं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं गृणुद्धं च वरं मत्तो देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गान् वेतालान् ग्रहा ब्रह्मराक्षसाः न रोगावातिकापैता श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः संभविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्ति मुक्ति न दूरतः
देवा भवत्सु यद्दुःखं कथ्यतां तद्संशयम् नाशयामि न सन्देहश्चात्र कारुणरेव च। एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचिर्वृषा। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता। देवा ऊचुः जय विष्णु रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविंद महायज्ञस्वरूपक महाविष्णु ध्रुवेशाद्य जगद उत्पत्ति कारण मत्स्यावतारे वेदानां उद्धाराधार रूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः। जयाकूपार दैत्यारे सुरकार्य समर्पक अमृतात्ते करेशाना कूर्म रूपाय ते नमः। जयादिदैत्यनाशार्थ मादिसूकर रूपधृक् मह्योदार कृतोद्योग कोल रूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरधृतांगं तस्मै नृहरये नमः। वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तं महिम्योषा उञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ यौषौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारास्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तोदयानिधिः। इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टांगं विबुधर्षभाः। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं। गृणुद्धं च वरं मत्तो देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गान् वेतालान् ग्रहा ब्रह्मराक्षसाः। न रोगावातिकापैता श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति। सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः
संभविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्ति मुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद्संशयम् नाशयामि न सन्देहश्चात्र कारुणरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचिर्वृषा। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णु रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविंद महायज्ञस्वरूपक महाविष्णु ध्रुवेशाद्य जगद उत्पत्ति कारण मत्स्यावतारे वेदानां उद्धाराधार रूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृतात्ते करेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थ मादिसूकररूपधृक् मह्योदारकृतोद्योग कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरधृतांगं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तं महिम्योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ यौषौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टांगं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणुद्धं च वरं मत्तो देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गान् वेतालान् ग्रहा ब्रह्मराक्षसाः
न रोगावातिकापैता श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्ति मुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद्संशयम् नाशयामि न सन्देहश्चात्र कारुणरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचिर्वृषा। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णु रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविंद महायज्ञ स्वरूपक महाविष्णु ध्रुवेशाद्य जगद उत्पत्ति कारण मत्स्यावतारे वेदानाम् उद्धाराधार रूपक सत्यव्रतधराधीश मत्स्य रूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृतात्ते करेशाना कूर्म रूपाय ते नमः जयादिदैत्यनाशार्थ मादिसूकर रूपधृक् मह्योदार कृतोद्योग कोल रूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरधृतांगं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तं महिम्योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ यौषौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टांगं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणुद्धं च वरं मत्तो देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः
मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गान् वेतालान् ग्रहा ब्रह्मराक्षसाः न रोगावातिकापैता श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्ति मुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद्संशयम् नाशयामि न सन्देहश्चात्र कारुणरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचिर्वृषा। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णु रमेशाद्य महापुरुषपूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविंद महायज्ञस्वरूपक महाविष्णु ध्रुवेशाद्य जगद उत्पत्ति कारण मत्स्यावतारे वेदानाम् उद्धाराधार रूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृतात्ते करेशाना कूर्म रूपाय ते नमः जयादिदैत्यनाशार्थ मादिसूकर रूपधृक् मह्योदार कृतोद्योग कोल रूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरधृतांगं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तं महिम्योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ यौषौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टांगं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं
गृणुद्धं च वरं मत्तो देवाः परमदुर्लभम् ददामि परमप्रीतः स्तवस्यासस्य प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गान् वेतालान् ग्रहा ब्रह्मराक्षसाः न रोगावातिकापैता श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्ति मुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद्संशयम् नाशयामि न सन्देहश्चात्र कारुणरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचिर्वृषा सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णु रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविंद महायज्ञस्वरूपक महाविष्णु ध्रुवेशाद्य जगद उत्पत्ति कारण मत्स्यावतारे वेदानाम् उद्धाराधार रूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृतात्ते करेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थ मादिसूकररूपधृक् मह्योदार कृतोद्योग कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरधृतांगं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तं महिम्योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ यौषौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टांगं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः
श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणुद्धं च वरं वत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठति स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गान् वेतालान् ग्रहा ब्रह्मराक्षसाः न रोगावातिकापैता श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्ति मुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद्संशयं नाशयामि न सन्देहश्चात्र कारुणरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचिर्वृषा सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णु रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविंद महायज्ञस्वरूपक महाविष्णु ध्रुवेशाद्य जगद उत्पत्ति कारण मत्स्यावतारे वेदानां उद्धाराधार रूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृतात्ते करेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थ मादिसूकररूपधृक् मह्योदार कृतोद्योग कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरधृतांगं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तं महिम्योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ यौषौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं
प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणुद्धं च वरं मत्तो देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गान् वेतालान् ग्रहा ब्रह्मराक्षसाः न रोगावातिकापैता श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्ति मुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद्संशयम् नाशयामि न सन्देहश्चात्र कारुणरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचिर्वृषा। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णु रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविंद महायज्ञस्वरूपक महाविष्णु ध्रुवेशाद्य जगद उत्पत्ति कारण मत्स्यावतारे वेदानाम् उद्धाराधार रूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृतात्ते करेशाना कूर्मरूपाय ते नमः जयादिदैत्यनाशार्थ मादिसूकर रूपधृक् मह्योदार कृतोद्योगा कोलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरधृतांगं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तं महिम्योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ यौषौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्
जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुःसहं वृणुद्धं च वरं मत्तो देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गान् वेतालान् ग्रहा ब्रह्मराक्षसाः न रोगावातिकापैता श्लेष्मसम्भविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनान् नृणां भुक्ति मुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तद्संशयं नाशयामि न सन्देहश्चात्र कारुणरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचिर्वृषा सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गद्गदस्वरसत्कृता देवा ऊचुः जय विष्णु रमेशाद्य महापुरुषपूर्वज दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविंद महायज्ञस्वरूपक महाविष्णु ध्रुवेशाद्य जगद उत्पत्ति कारण मत्स्यावतारे वेदानाम् उद्धाराधार रूपक सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृतात्ते करेशाना कूर्म रूपाय ते नमः जयादिदैत्यनाशार्थ मादिसूकर रूपधृक् मह्योदार कृतोद्योग कोल रूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरधृतांगं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्येश्वरमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरच्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तं महिम्योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ यौषौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते
कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारास्ते देवा भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं येन त्वया देव कोऽन्यस्तत्तो दयानिधिः। इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ। भवतां नाशयिष्यामि दुःखं परमदुःसहं। वृणुद्धं च वरं मत्तो देवाः परमदुर्लभं। ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठते स्तोत्रं कल्य उत्थाय मानवः। मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा। नोपसर्गान् वेतालान् ग्रहा ब्रह्मराक्षसाः। न रोगावातिकापैता श्लेष्मसम्भविनस्तथा। नाकालमरणं तस्य कदापि च भविष्यति। सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः। सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम्। एतस्य पठनान् नृणां भुक्ति मुक्ति न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तद्संशयम्। नाशयामि न सन्देहश्चात्र कारुणरेव च। एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचिर्वृषा कपिम्।